ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे किं किं पठितं तदेकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। अस्मिन् प्रकरणे अस्माभिः तत्र गतपाठे क्रमशः एते विषयाः पठिताः। अस्माकं गतपाठः प्रवृत्तः 18 पाठः। तत्र सर्वादौ इदं किमोरीष्की इति सूत्रस्थः विचारः कृतः। तत्र इदम् इत्यस्य स्थाने ईश्, किम् इत्यस्य स्थाने च की इति भवति दृग्दृशवतुषु परेषु। तत्र क्रमशः ईदृशः, कीदृक्, कीदृशः, ईदृक् ईदृशः, कीदृक् कीदृशः इति इमानि उदाहरणानि दृष्टानि। ततः ग्रन्थकारेण उक्तं वतुपः उदाहरणं तु अग्रे वक्ष्यते तद्धितेषु इति। ततः वार्तिकं पठितं। दृक्षे चेति वक्तव्यं, नाम दृक्षे परतः अपि इदं किमोरीष्की इति भवति। ततः ईदृक्षः, कीदृक्षः इति रूपद्वयं साधितं। ततः अस्मिन् क्रमे पठितं सूत्रम् आसर्वनाम्नः इति शब्दाधिकारे यत् पूर्वं पठितं तद् अष्टाध्याय्याम् अस्मिन् क्रमे भवति इति कृत्वा तस्य स्मरणं कृत्वा तत्सम्बन्धिनं वार्तिकम् अपि अत्र पठितवान्। दृक्षे च इति तत्र आत्वं दृक्षे परतः अपि भवति इति उक्तम्। अतः त्रीणि रूपाणि तत्र इमानि रूपाणि कानि? तादृक्, तादृशः, तावान्, तादृक्षः इति इमानि रूपाणि अस्माभिः साधितानि। ततः अदस् शब्दविषये अपि रूपव्यवस्था दृष्टा। अमूदृशः, अमूदृग्, अमूदृक्षः इत्यादीनि रूपाणि दृष्टानि। ततः परं वयं षत्वविधायकं सूत्रं पठितवन्तः। समासेऽङ्गुले सङ्गः, तस्य च विशिष्टः अर्थः दृष्टः। अङ्गुलिशब्दात् सङ्गस्य सस्य मूर्धन्यः स्यात् समासे इति अङ्गुलिशङ्गः इति रूपं साधितं। प्रत्युदाहरणं तु समासविरहः एव, नाम समासाभावः एव प्रत्युदाहरणं भवति इति कृत्वा उक्तम् अङ्गुलेः सङ्गः इत्यत्र तु षत्वं न समासाभावात्। ततः सूत्रं पठितम् अस्माभिः। भीरोः स्थानं, भीरुशब्दात् स्थानस्य सस्य मूर्धन्यः स्यात् समासे इति तस्य अर्थः। भीरुष्ठानम् इति उदाहरणं च साधितम्। ततः अपरं षत्वविधायकं सूत्रं पठितं। ज्योतिरायुषस्तोमः इति। तत्र आभ्यां नाम ज्योतिस् इति शब्दात् अपि च आयुस् इति शब्दात् इत्यर्थः। स्तोमस्य सस्य मूर्धन्यः स्यात्, मूर्धन्यः भवति कदा? समासे। उदाहरणद्वयं दृष्टं। ज्योतिष्टोमः, आयुष्टोमः इति। तत्र समासे किं नाम समासे एव एषा व्यवस्था भवति। समासः नास्ति यदि तर्हि स्तोमशब्दस्य षत्वं न भवति। तत्र ज्योतिषः स्तोमः इत्येव वक्तव्यम्, आयुषः स्तोमः इत्येव वक्तव्यम् इति एतावान् विषयः अस्माभिः पठितः। व्याख्यात्रा तु तत्र समासेऽङ्गुले सङ्गः, भीरोः स्थानं, ज्योतिरायुषस्तोमः इति एतत् सूत्रत्रयविषये किमपि उच्यमानं वर्तते। नाम आहत्य एतत् सूत्रत्रयविषये
कश्चन विचारः क्रियमाणः वर्तते, तं विचारं वयम् इदानीं पठित्वा अग्रिमं सूत्रं प्रति प्रवेक्ष्यामः। अग्रिमं सूत्रमपि षत्वविधायकमेव वर्तते, परन्तु ततः पूर्वम् इतः पूर्वम् अस्माभिः यत् सूत्रत्रयं षत्वसम्बद्धं पठितं तद्विषये व्याख्याता किं कथयन् अस्ति तद् एकवारं वयं ज्ञास्यामः। तत्र एतावता अस्माकम् 18 पाठः प्रवृत्तः। अद्य तावत् 19 पाठः एषः आरभ्यते। आम्, पश्यन्तु, व्याख्यातारं ज्योतिरायुषस्तोमः कथयति। अत्र त्रिसूत्र्यां, नाम एषा या त्रिसूत्री वर्तते, का? समासेऽङ्गुले सङ्गः भीरोः स्थानं ज्योतिरायुषस्तोमः। त्रिसूत्र्याम् अङ्गुलेः सङ्गः, भीरोः स्थानं, ज्योतिषः स्तोमः, आयुषः स्तोमः इत्याद्यर्थे प्रत्यासत्या तयोः पदयोः समासे सति उत्तरपदस्थस्य सस्य शः इत्यर्थः इति। नाम तद् इत्याद्यर्थे अर्थाः उक्ताः, विग्रहपूर्वकम् अर्थाः उक्ताः आदौ केन? व्याख्यात्रा। नाम पुनः पश्यन्तु, अङ्गुलेः सङ्गः, भीरोः स्थानं, ज्योतिषः स्तोमः, आयुषः स्तोमः इत्याद्यर्थे, नाम विग्रहपूर्वकम् अर्थस्पष्टताम् उक्त्वा कथयति। इत्याद्यर्थे प्रत्यासत्या नाम सामीप्यद्वारा तयोः पदयोः समासे सति, नाम यदा समासः भवति, उत्तरपदस्थस्य सस्य शः इत्यर्थः भवति। नाम यत् उत्तरपदे यत् सकारः वर्तते तस्य स्थाने षत्वं भवति। एषः च विषयः अस्माभिः तत्र एतस्याः त्रिसूत्र्याः सूत्रार्थपठनसमये, उदाहरणसाधनसमये ज्ञातः। नाम अस्माभिः ज्ञातः विषयः एव अत्र उच्यमानः अस्ति, नूतनं किमपि नास्ति। प्रत्यासत्या इति यद् कथयन् अस्ति, नाम तदेव, यदा एतेषां विग्रहाणां, ये विग्रहाः प्रदर्शिताः, के? अङ्गुलेः सङ्गः, भीरोः स्थानं, ज्योतिषः स्तोमः, आयुषः स्तोमः इति नाम प्रत्यासत्यां, नाम अनयोः परस्परं सामीप्यद्वारा अन्वयविशेषः यः वर्तते, अतः समासे सति एव तत्र प्रत्यासत्तिर्नाम सामीप्यं, सामीप्यविशेषः। अतः तत्र नाम एतेषां सूत्राणामपि प्रत्यासत्तिरेव वर्तते। यतः अष्टाध्याय्याम् एकत्रैव एते पठितानि सन्ति इमानि सूत्राणि। अतः तत्र कार्यं समानमेव अस्ति त्रयाणामपि इति अर्थः। अतः सस्य शः भवति इति। अस्तु, कथयति तद्ध्वनयन् प्रत्युदाहरति अङ्गुले सङ्गः इत्यादि। तत्तु अस्माभिः पठितमेव। नाम अत्र एकमेव कार्यं, षत्वमेव कर्तव्यं, समासे एव च कर्तव्यम्। अपि च समासे इति पदं, समासे अङ्गुले सङ्गः इत्यतः समासे इत्यस्य अनुवर्तनं, नाम समासे एव इदं कार्यम् इति तत्र प्रत्यासत्या त्रिषु अपि सूत्रेषु तस्य सम्बन्धः भवति। कस्य? समासे इत्यस्य। प्रत्यासत्ति नाम एते समीपे एव पठिताः वर्तन्ते, ततः अनुवृत्तिः आगच्छति इति समासे इत्यस्य। अतः तावानेव विशेषः, अत्र महान् विशेषः यः कोऽपि नास्ति। तद्ध्वनयन् प्रत्युदाहरति अङ्गुलेः सङ्गः इति, तत्प्रत्युदाहरणम् अस्माभिः दृष्टमेव। अग्रे कथयति इणकोः इत्यत्र, इणकोः इति अनुवर्तते व्याख्यानात्। कुतः अनुवर्तते? सप्तपञ्चाशं सूत्रं वर्तते। इणकोः नाम इणः कवर्गाच्च परतः एव अत्र षत्वं भवति। तर्हि पश्यन्तु, सर्वत्र परिशीलयन्तु, किम् इणकोः परः अत्र सवर्णः वर्तते वा? अङ्गुलिसङ्गः, इणः परः स अस्ति, सत्यं। भीरुस्थानम्, अत्रापि उकारः अस्ति, इण तस्मात् परः अस्ति स, अतः षत्वं भवति। ज्योतिस् स्तोमः,
इत्यत्र ज्योतिषस्तोमः इत्यत्र तु सकारः यः अस्ति सः इणप्रत्याहारेण अन्तर्भवति खलु। इणप्रत्याहारः परेण णकारेण गृह्यते चेदपि न भवति, यथा शशसर् इत्यत्र वर्तते। अतः ज्योतिषस्तोमः इत्यत्र तर्हि षत्वं न स्यात् यदि इणकोः इति उच्येत, न वा? ज्योतिष इत्यस्य सकारस्य तु षकारः सिद्ध्येत। ओहो हाँ, एषः कथयति नेह इति। मया उक्तम् इह इति, क्षन्तव्यः। व्याख्याता कथयति नेह इणकोः इत्यनुवर्तते, तदेव। अतः एव अहम् इष्टवान् यत् एकमेकं परिशीलयामः, अन्यथा भ्रमः एव भवति स्म। न इह इणकोः अनुवर्तते, व्याख्यानात् सत्यम्। इणकोः इति यदि अनुवर्तेत तर्हि ज्योतिषस्तोमः इत्यादीनां सिद्धिः न स्यात्। कुतः? स इति वर्णः इणप्रत्याहारेण अन्तर्भवति, अतः। समीचीनम्। अतः एतदेव प्रयोगान् दृष्ट्वैव अत्र व्याख्यानं क्रियते यत् इणकोः इत्यस्य अनुवर्तनम् अत्र नास्ति इति। एवं किल इति एतावान् विशेषः एतत् त्रिसूत्र्यां वर्तते। अस्तु, इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति सुषामादिषु च इति। तत्र कथं विग्रहः, पदच्छेदः? सुषामादिषु इति सप्तमी विभक्तेः एकवचनं भवति। सुषाम आदिः येषां, सुषाम आदिः येषां ते। सुषाम वा सुषामा वा? उदाहरणं किं साधनीयं? सुषामा इत्येव। सुषामा आदिः येषां ते, कथं सिद्धिः भविष्यति तत्तु अनुपदमेव ज्ञास्यते। ते सुषामादयः, तेषु सुषामादिषु बहुव्रीहिः भवति अत्र समासः पदे, अस्मिन् पदे। कस्मिन् पदे? सुषामादिषु इति। च इति तु अव्ययं भवति। ततश्च स इत्यस्य अनुवर्तनं भवति, एवं किल? सहे साडस्सः वा इति वा किं वा? तत्र समासेऽङ्गुले सङ्गः, सहे साडस्सः इत्यस्मात् सः इति अनुवर्तते। समीचीनम्। अस्तु, अग्रे किं किम् अनुवर्तते? अपदान्तस्य मूर्धन्यः इति तु अस्ति एव। नुं विसर्जनीय शर्व्यवायेऽपि इत्यपि आयाति संहितायाम् इत्यपि अस्ति। व्याख्याता किमपि कथयति वा? न कथयति, स्पष्टम् इत्येव कथयति। अस्तु, स्पष्टं यदि तर्हि मूले पश्यामः किम् उक्तं। मूले उक्तं सस्य मूर्धन्यः इति। नाम सुषामादिः कश्चन गणः, तस्मिन् गणे ये पठिताः वर्तन्ते शब्दाः ते सुषामादयः। तेषु सुषामादिषु शब्देषु सकारस्य मूर्धन्यादेशः भवति। तत्र यः सवर्णः अस्ति तस्य मूर्धन्यादेशो भवति। समीचीनं। तर्हि अस्माभिः अत्र अधुना सुषामादिगणः एकवारं द्रष्टव्यः। तस्मिन् गणे के शब्दाः अन्तर्भवन्ति एकवारं गणपाठः पठनीयः। अस्तु, भवतां पुरतः गणपाठः यदि अस्ति पश्यन्तु, अन्यथा अहं पठामि, शृण्वन्तु। सुषामा, निःक्षामा, दुःक्षामा, सुषेधः, निषेधः। निषेधशब्दोऽपि तत्रैव अस्ति। निःषेधः, दुःषेधः, सुषन्धिः, निःषन्धिः, दुःषन्धिः, सुष्ठु, दुष्ठु, गौरिशक्तः संज्ञायाम् इति प्रायः गणसूत्रमस्ति अत्र। अग्रे प्रतिक्षणिका, जलाशाहं, जलाषाढं, नौषेचनं,
दुन्दुभिषेवणं दुन्दुभिषेचनम् एति संज्ञायामगात् इत्यपि गणे पठितम्। तत्र कुतः पठितम् इति पश्यामः। यदि विचारः आगमिष्यति तर्हि ज्ञास्यामः, यद्यपि सूत्रम् अग्रिमम् अस्ति एव। अस्तु, ततः नक्षत्राद्वा इत्यपि अग्रे सूत्रमेव अस्ति, परन्तु गणे पाठः कृतः कुतः कृतः पश्यामः। अग्रे हरिषेणः, रोहिणीषेणः इति सुषामादिः आकृतिगणः। एवं जातीयकाः अन्येपि शब्दाः अत्र अन्तर्भावयितुं शक्याः इत्यर्थः। अस्तु, किं कथयति? शोभनं साम यस्य सुषामा इति कथयति। उदाहरणं ददाति इत्यर्थः। सुषामा इति साधनीयं, तर्हि शोभनं साम नाम सामवेदस्य अतीव उत्तमतया सुन्दरतया गानं करोति यः, सः सुषामा इति। तत्र सुशोभनं साम यस्य इति लौकिकविग्रहे, अलौकिकविग्रहः भवति सामन् सु। साम इति सामन् इति शब्दः नपुंसकलिङ्गे भवति, वयं जानीमः। अतः सामन् सु इत्यवस्थायां बहुव्रीहि समासः, प्रातिपदिकसंज्ञा सुब्लुक् सामन् इत्यवस्थायां सुषामादिषु च इत्यनेन सूत्रेण अत्र सुषामादिगणपठितत्वात् सु इत्यस्मात् शब्दात् परतः साम इत्यस्य सकारस्य षत्वं भवति, सुषामन् इति जायते। ततः सुप्रत्ययः, उपधादीर्घः, सुलोपः, नलोपः, सुषामा। यथा राजन् इत्यस्य राजा, तद्वत् सुषामन् इत्यस्य सुषामा। एवं रीत्या रूपम् अत्र ज्ञातव्यम्। सुषामा, सुषामाणौ, सुषामाणः, सुषामाणं, सुषामाणौ, एवं रीत्या रूपाणि अग्रे भवन्ति। राजन् शब्दः यथा तथा। अस्तु, अग्रे द्वितीयम् उदाहरणं दत्तवान्, सुषन्धिः इति। शोभनः सन्धिः यस्य, नाम यः सन्धिं कर्तुं, सन्धिकार्यादि कर्तुं व्याकरणगतः सन्धिः वा अथवा लोके क्रियमाणः सन्धिः वा, अतः सः सन्धिः यस्य शोभनः इति पूर्वदेव बहुव्रीहि समासः, प्रातिपदिकसंज्ञा सुब्लुक् सुसन्धि इति लभ्यते। सुसन्धि इत्यवस्थायां षत्वं भवति। केन? सुषामादिषु च इत्यनेन। एवमेव अन्यानि अपि तत्र शब्दरूपाणि अस्माभिः अस्मिन् गणे पठितानि एव, तानि अपि अत्र द्रष्टुं शक्यन्ते। तत्र गणसूत्रद्वयं यद् पठितम्, एति संज्ञायाम् अगात् नक्षत्राद्वा, तद्विषये यद्यपि व्याख्यात्रा तु न किमपि उच्यते, न च तत्त्वबोधिन्यां सद्यः अत्र दृश्यते, परन्तु मया एकत्र गणपाठः अस्ति, तत्र किमपि उक्तं पादटिप्पण्यां मम सविधे यः गणपाठः वर्तते, तत्र एति संज्ञायामगात् इत्यत्र कथयति। एति संज्ञायां नक्षत्राद्वा इत्यनयोः गणसूत्रत्वमेव न्याय्यम् इति। नाम अष्टाध्याय्यामपि एतत् सूत्रद्वयं पठितं वर्तते, तर्हि तत्र सम्पादकः कश्चन विद्वान् लिखन् अस्ति, नाम अनयोः गणसूत्रत्वमेव न्याय्यं। नाम तत्र पृथक्तया अष्टाध्याय्यामपि किमर्थं पठितं, तत्र किं प्रयोजनं स्यात् इति तु अत्र नोच्यते। परन्तु एकवारम् अस्मिन् विषये अस्माभिः काशिका खलु द्रष्टुं शक्या इति भाति। एकः व्याख्याता कथयति, उक्तगणपाठे एति संज्ञायामगात् नक्षत्राद्वा एतत् सूत्रद्वयम् अपि पठितं वर्तते, परन्तु अद्यत्वे प्रचलितायां पाणिनीय अष्टाध्याय्याम् अथवा पाणिनीय अष्टाध्याय्याः सूत्रपाठे उक्तसूत्रद्वयं यद् वर्तते, तेषां स्वतन्त्ररूपेण मूले अपि पाठः दृश्यते, पाठस्य व्यवहारः जायमानः वर्तते। तत्र
सिद्धान्तकौमुद्याम् एतत् सूत्रद्वयं यद् वर्तते तस्य सूत्रद्वयस्य अत्र पृथक्तया पाठः कृतः दृश्यते सूत्रत्वेन इति कश्चन व्याख्याता कथयन् अस्ति, हिन्दीव्याख्याता। तस्य मया भवतां पुरतः अत्र नाम स्वारस्यं नाम तस्य अनुवादं कृत्वा अहं भवतां पुरतः उक्तवान्। भवतु नाम अस्माभिः एकवारं सकृदत्र काशिका द्रक्ष्यते। सूत्रसङ्ख्या का वर्तते? सुषामादिषु च 8368 838368 68 सूत्रसङ्ख्या अस्ति इति चेत् एवं तत्र किं कथयति एषः इति चेत् तत्र इदं सूत्रम् अस्ति अपि मानवा इति द्रष्टव्यं। सदिरप्रतेः इति 66, स्तम्भेः 67, अवाचालम्बनाव्यूर्जयोः इति अग्रिमं सूत्रं वर्तते। तर्हि काशिकायाम् इदं सूत्रं न दृश्यते वा? 68 नास्ति खलु, 99 अस्ति किं? 98 सुषामादिषु च। तर्हि मया अग्रे मया सङ्ख्या सम्यक् न दृष्टा। अत्र पश्यामः। किं कथयति? आदौ उदाहरणानि ददाति काशिकाकारः। ततः सन्ति अत्र विचाराः तेन बहवः कृताः। अस्माकम् अपेक्षिते विचारे सः किं कथयन् अस्ति तत् पश्यामः। एति संज्ञायाम् अगात् गणसूत्रम् एकारस्य सकारस्य मूर्धन्यादेशः भवति। अस्तु, सः गणसूत्रत्वेन पाठम् अङ्गीकृतवान् अस्ति। नक्षत्राद्वा इत्यपि सूत्रत्वेन तेन अङ्गीकृतम् अस्ति। अपि च ह्रस्वात्तादौ तद्धिते इत्येव साक्षात् पठितवान्। पृथक्तया सूत्रत्वेन तेन गणना न कृता। तत्र अपि एकः सम्पादकः लिखति पादटिप्पण्यां। क्व गणसूत्रे गणसूत्रं किम्? एति संज्ञायामगात् इति कथयति। गणसूत्रमिदं मुद्रितकाशिकायां सिद्धान्तकौमुद्यादिषु च अष्टाध्यायीरूपेण अष्टाध्यायीसूत्रेण पठितं। तत्तु न्यासपदमञ्जरिविरुद्धं। नक्षत्राद्वा इत्यस्य कृते कथयति इदं गणसूत्रमेव न तु अष्टाध्यायीसूत्रमिति बोध्यम्। ओहो, अस्तु, भवतु। तर्हि विषयः स्पष्टः अस्माकं। नाम अत्र अस्माकं स्पष्टता का जाता नाम तत्र कौमुद्यादिषु इदं सूत्रत्वेन पठ्यमानं वर्तते। क्वचित् काशिकायामपि पठ्यते केषुचित् पाठेषु, परन्तु सर्वत्र नास्ति। परन्तु पाठद्वये स्वारस्यं तु नास्ति। कुतः? यत् सूत्राभ्यां साधनीयं नाम अष्टाध्याय्यां पाठत्वेन यत् साधनीयं तद् गणपाठे पाठसामर्थ्यादेव सिद्ध्यति। परन्तु सद्यः वयं कौमुद्याः पाठानुसारं तु एतद् गणसूत्रद्वयं तत्र पृथक्तया पठन्तः स्मः। नाम अत्र गणसूत्रत्वेन न प्रदर्शितम् इदम्। अतः वयं पृथक्तया एतद् पठामः। किञ्च काशिकायाः व्याख्यातृभ्यां हरदत्तजिनेन्द्रबुद्धिभ्याम् अर्थात् पदमञ्जरीकारेण न्यासकारेण च एतत् सूत्रद्वयं गणपाठे एव अनुमतं वर्तते। तर्हि एतेन ज्ञायते यत् अस्य एकत्रैव क्वचित् पाठः अस्माभिः कर्तव्यः अथवा विद्वद्भिः तत्र गणपाठे अपि अस्य एतयोः सूत्रयोः पाठः अथवा नाम अष्टाध्याय्यामपि एतयोः सूत्रयोः पाठः यः अस्ति तत्र किमपि प्रयोजनं न दृष्टम्। अतः तत्र एकत्रैव पाठः अस्य अङ्गीकर्तव्यः। गणपाठे वा सूत्रत्वेन वा। दीक्षितस्तु सूत्रत्वेनैव पाठं कुर्वन् अस्ति। अतः वयं सूत्रत्वेनैव अग्रे पठिष्यामः।
यद्यपि कदाचित् अष्टाध्याय्याम् अस्माभिः पूर्वं दृष्टम् अस्ति, एतादृशी स्थितिरपि अस्माभिः दृष्टा वर्तते, यत् समानं सूत्रम् अष्टाध्याय्यामपि भवति तदेव सूत्रं गणपाठे अपि भवति। यथा सर्वादीनि सर्वनामानि तत्र द्वित्राणि सूत्राणि अष्टाध्याय्यामपि वर्तते, गणपाठे अपि वर्तन्ते, एवं खलु। परन्तु तदेव स्वमज्ञातिन्धनाख्यायाम् इत्यादीनि यानि सूत्राणि वर्तन्ते तानि, परन्तु तेषां सूत्राणां गणपाठे पृथक्तया, नाम गणपाठे अपि तेषां पाठः, अष्टाध्याय्यामपि तेषां पाठः यः कृतः तस्य तु प्रयोजनानि अस्माभिः तत्र स्फुटतया दृष्टानि आसन्। अतः तादृशम् अत्र प्रयोजनं नास्ति इति कृत्वा क्वचित् एकत्रैव पाठः तस्य कर्तव्यः इति तु अस्माभिः तत्र एतावता विवेचनेन काशिकादीनां ग्रन्थानां दर्शनेन ज्ञातम्। अस्तु, एवं तर्हि एतावान् विशेषः सुषामादिषु च इति सूत्रगतः अस्ति। व्याख्यात्रा उक्तं स्पष्टं, स्पष्टं चेत् स्पष्टम्। अस्तु, वयमग्रे गच्छामः, अस्माभिः स्पष्टीकृतञ्च। अस्तु, सूत्रमग्रे एति संज्ञायामगात् इति तदेविदं सूत्रं, यस्मिन् विषये अस्माभिः अधुनैव चर्चा कृता। सद्यः वयम् अष्टाध्यायीसूत्रमिति मत्वा पठामः अथवा गणपाठसूत्रं वा मत्वा पठामः, क्लेशो नास्ति। परन्तु एकत्रैव क्वचित् पाठः अस्माभिः अनुमन्तव्यः, उभयत्र पाठस्य प्रयोजनाभावात्। आम्, एति, एत् इति तकारान्तस्य तपरयुक्तस्य एत् इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति, एति। ततः संज्ञायां, संज्ञा इत्यस्य शब्दस्य सप्तमी विभक्तिः भवति। अगात्, पञ्चमी विभक्तेः एकवचनम् अस्ति। कथं विग्रहः तत्र? न गः अगः, तस्मात् अगात्। तत्पुरुष नै तत्पुरुषसमासः वर्तते। सहे साडस्सः इत्यस्मात् सः इत्यनुवर्तते। विसर्जनीयं शर्व्यवा येपि इति आयाति, अपदान्तस्य मूर्धन्यः इति च अस्ति। इणकोः इत्यस्यापि अनुवर्तनं दर्श्यमानं वर्तते क्वचित् केनचित्, प्रथमवृत्तिकारेण दर्श्यमानं वर्तते। परन्तु इतः नाम तत् सूत्रत्रयी यद् अस्माभिः सुषामादिषु इत्यतः पूर्वं यत् सूत्रत्रयी पठिता तत्र तु न सम्बध्यते इति अस्माभिः पूर्वं पठितम्। अस्तु, अत्र इणकोः अस्ति मानव इति तु उदाहरणानि दृष्ट्वा अस्माभिः स्पष्टीकर्तुं शक्यते अयं विषयः। अस्तु, इणकोः इत्यस्य अनुवर्तनम् अस्ति, मूले एव वक्ष्यते ग्रन्थकारेण। भवतु, तत्र व्याख्याता किं कथयति पश्यामः। एकारे परे सस्य शः स्यात् इत्यर्थः। नाम एकारः नाम तादृशः सवर्णः यस्मात् सवर्णात् परतः ए वर्णः भवतु। कः वर्णः भवतु? ए वर्णः। नाम पूर्वपदस्य अन्ते इणकवर्गस्थः कश्चन वर्णः, ततः परे कीदृशः सवर्णः अपेक्षितः? नाम उत्तरपदस्य आद्यः वर्णः कीदृशः सवर्णः अपेक्षितः इति चेत् ए परः सवर्णः अपि ए परः सवर्णः अपेक्षितः। अर्थात् यस्मात् परतः ए इति भवतु तादृशः सवर्णः, अर्थात् से इति अवश्यम् अपेक्षितं परतः। से इति यदि परतः भवति तदा तस्य से इत्यस्य सकारस्य षत्वं भवति, एवं खलु। संज्ञायां गम्यमानायाम् इत्यपि तत्र अवधानं कर्तव्यम्। अगात्, निषेधः तत्र कश्चन उक्तः, नाम एषः स वर्णः यस्मात् परतः ए अस्ति तादृशः से इति व्यञ्जनस्वरसमुदायः इणकवर्गाभ्यां परतः अपेक्षितः सत्यं,
इणः परः वा अथवा कवर्गात् परः अपेक्षितः सत्यं, परन्तु कवर्गे अपि गकारात् परः यदि भवति तर्हि षत्वं न भवति। अतः अत्र अयं निषेधः उक्तः अगात् इति। नाम गकारात् परः न अपेक्षितः। अन्ये सर्वेपि वर्णाः इणकवर्गस्थाः भवितुम् अर्हन्ति पूर्वपदस्य अन्ते, परन्तु गकारः एकः अस्ति यदि, तर्हि तस्मात् परतः तत्र विद्यमानस्य सकारस्य षत्वं न भवति इति, सकारस्य षत्वं न भवति इति सूत्रार्थः। मूले किमुक्तं, शेषपूर्णेनैव मूलेपि सूत्रस्य व्याख्यानं कृतं, किं सस्यमूर्धन्यः इति। व्याख्यात्रा तु एकारे परे सकारस्य शः स्यात् इति एतावदेव उक्तम्। अन्यः विषयः अस्माभिः स्वयं मूले विद्यमानः पठनीयः वर्तते। किमुदाह्रियते? हरिषेणः इत्युदाह्रियते। तत्र हरिषेणः इत्यत्र विग्रहः कथम् इति चेत् हरयः सेना यस्य, हरिः नाम वानरार्थे अपि उपयुज्यते। हरयः बहवः अर्थाः सन्ति, उपयुक्तम् अर्थं वयं तत्र प्रसङ्गानुरोधेन स्वीकर्तुं शक्नुमः। हरयः सेना यस्य सः हरिषेणः इत्युच्यते। हरिजस् सेनासु इत्यवस्थायां बहुव्रीहिसमासः प्रातिपदिकसंज्ञा सुलुक् हरिसेना इति लभ्यते। एवं वा न वा? तर्हि अत्र पश्यन्तु, हरि इत्यत्र रेफोत्तरवर्ती इकारः यः अस्ति सः इण् प्रत्याहारे अन्तर्भवति। तस्मात् परः तादृशः सकारः अस्माकं कृते लब्धः वर्तते, यस्मात् सकारात् परतः एत् अस्ति, अर्थात् एकारः अस्ति। अतः अस्य सेना इत्यस्य सकारस्य षत्वं भवति, हरिषेणा इति सिद्ध्यति। हरिषेणा इत्यवस्थायां गोस्त्रियोरुपसर्जनस्य इत्यनेन सूत्रेण अत्र सेना इति स्त्रीप्रत्ययान्तस्य ह्रस्वः भवति, अकारः तत्र आगच्छति, हरिषेण। हरिषेण इत्यस्मात् सुप्रत्ययः सस्य ऋत्वविसर्गे सति हरिषेणः इति सिद्ध्यति। समीचीनम्। इदानीम् एकम् उदाहरणं संसाध्य ततः उदाहरणान्तराणि द्रष्टव्यानि। तत्र वृत्तिकारेण तु एतद् नाम गणसूत्रत्वेनैव स्वीकृतं वर्तते। सः वारिषेणः, जानुषेणी इत्यादीनि अपि उदाहरणानि तत्र वदन् अस्ति। एवं खलु? अस्तु, तत्रापि विग्रहाः सुकराः एव। भवतु, अग्रे गच्छामः। पृच्छति एति किं, प्रत्युदाहरणं ददाति। एति किं हरिसक्थं, नाम तादृशः सकारः एव परतः अपेक्षितः, यस्मात् परतः एकारः भवति। यदि सकारात् परतः एकारः न भवति तदा तु इदं षत्वं न भवति इत्यर्थः। तर्हि हरिसक्थम् इति उच्यते। एवं खलु? अत्र विग्रहः कथञ्चिदपि कर्तुं शक्यते, षष्ठी तत्पुरुषत्वेन वा अथवा कथञ्चित् वा। हरेः सक्थि हरिसक्थम्, एवं खलु? बहुव्रीहौ सक्थ्यक्षणोः स्वाङ्गात् शच् इति। तथा यदि, तर्हि अत्र समासः बहुव्रीहिस्थः खलु वक्तव्यः। हरिसक्थम् इत्यत्र यतः सक्थि इत्यस्मात् तत्र अस्माकम् एतद् अपेक्षितं खलु, नाम समासान्तः अपेक्षितः भविष्यति खलु, तदा एव हरिसक्थम् इत्यस्य सिद्धिः भविष्यति। अतः प्रकृते तत्र समासः कथं द्रष्टव्यः, हरिसक्थम् इति यदि, तर्हि
तदस्ति चिन्तनीयम्। अथवा सक्थशब्दः इति स्वातन्त्र्येण अस्ति वा इति चेत् तत्र कल्पद्रुमे तु सक्थशब्दः अकारान्तः न दृश्यते, वाचस्पत्ये अपि न दृश्यते। अमरकोशे अपि सक्थशब्दम् अकारान्तम् अहं न पश्यन्नस्मि। विशेषेण इतोपि सूक्ष्मतया कोशाः द्रष्टव्याः भवतु नाम। यद्यपि हरि इत्यस्य अन्येपि बहवः अर्थाः भवितुम् अर्हन्ति। अतः हरिः सक्थिनि यस्य, तत्र बहुव्रीहौ सक्थ्यक्षणोः स्वाङ्गात् शच् इति खलु। अतः तद् बहुव्रीहिः खलु अपेक्षितः यदि शचाभाव्यं न वा। पूर्वं पठितमेव खलु अस्माभिः। यदि शचाभाव्यं समासान्तेन भाव्यं तर्हि बहुव्रीहिः अपेक्षितः। तर्हि तत्पुरुषम् अत्र न कर्तुं शक्नुयाम। तत्पुरुषं कर्तुं शक्नुयाम यदि सक्थिशब्दः तत्र अकारान्तोऽपि अस्ति। परन्तु अकारान्तः अस्ति इत्यत्र तु अन्वेषणं कर्तव्यम्। अकारान्तः यदि नास्ति, इकारान्तः एव अस्ति, तर्हि तु हरिसक्थम् इत्यत्र कथञ्चित् अस्माभिः बहुव्रीहिः एव आश्रयणीयः इति। हरिः वानरः अपि भवति, अतः तत्र अन्येपि अर्थाः भवन्ति। अतः अन्यान् अपि अर्थान् स्वीकृत्य तत्र बहुव्रीहेः सङ्गतिः द्रष्टव्या इति मम भाति। तत्र व्याख्यातारः तथा चतुराः सर्वेपि एकेन अपि विग्रहः न उक्तः अत्र। अहं प्रायः अत्र अधुनैव मम पुरतः 6 टीकाः वर्तन्ते। तासु चतस्रः टीकाः संस्कृतस्य, टीकाद्वयं हिन्द्याः वर्तते। येन केनापि अत्र विग्रहः न प्रदर्शितः। हरिसक्थम् इत्युक्त्वा अग्रे गताः। अपेक्षिते स्थाने यदि उच्येत तर्हि अस्मादृशानां पाठकानां तत्र एतादृशस्थाने निर्णयं स्वीकर्तुं कष्टं भवति। अस्तु, तथापि वयं स्वज्ञानबलात् यावत् एतावता अस्माभिः ज्ञायते, अर्ज्यते, तदनुसारम् अस्माभिः समन्वयनं क्रियते, तावदेव। अतः समन्वयनम् इदमेव। सक्थशब्दः अकारान्तः अस्ति वा इति अन्वेष्टव्यम् इति एकं। मया तु 3 कोशाः सद्यः एव दृष्टाः, न लब्धाः। सक्थ इति शब्दः अकारान्तः, नाम तत्र अकारान्तः न दृष्टः। तर्हि उपायः कः? यथा पूर्वम् अस्माभिः बहुव्रीहौ षजन्ताः नाम शच् इति समासान्तः सक्थशब्दः दृष्टः। तद्वद् अत्रापि बहुव्रीहिः आश्रयणीयः। बहुव्रीहौ सक्थ्यक्षणोः स्वाङ्गात् शच् इत्यनेन शचा तत्र सङ्गतिः कर्तव्या। परन्तु बहुव्रीहिः यदि साधनीयः तर्हि तत्र प्रसङ्गः द्रष्टव्यः। प्रसङ्गानुरोधेन च तत्र हरिशब्दस्य अपेक्षितः अर्थः बहुव्रीहि समासाय यः युक्तः अर्थः सः अत्र ग्राह्यः इति भवतु। अयमेकः विषयः। वयं तु अत्र चिन्तयन्तः स्मः एति किम् इति। तर्हि हरि इत्यत्र इण् तु अस्ति, परन्तु ततः परः सकारोपि अस्ति, परन्तु तत्र एत् परः सकारः नास्ति। नाम एत् परः भवतु यस्मात्, तादृशः सवर्णः नास्ति। अत्र सक्थम् इत्यत्र सकारात् परः अवर्णः वर्तते, न तु ए वर्णः वर्तते। अतः अत्र षत्वं न भवति। हरिषक्थम् इति न भवति, हरिसक्थम् इत्येव भवति। समीचीनम्। अग्रे कथयति संज्ञायां किं, संज्ञायां गम्यमानायामेव इदं। हरिषेणः काचित् संज्ञा, वारिषेणः काचित् संज्ञा। अतः तादृशसंज्ञायां गम्यमानायामेव इदं। यत्र तु संज्ञा नास्ति तत्र इदं न। यथा उदाहरति पृश्रुसेन इति वा, श्रु इति पश्यन्नस्मि अहं पाठे। नैव, पृथु इति अस्ति मम पुस्तके। पाठः किञ्चित् भ्रष्टः अस्ति, अतः भवतां पुस्तके अपि यदि श्रु अस्ति तर्हि तस्य स्थाने पृथु इति कर्तव्यं। परन्तु अत्रापि द्वित्राः पाठः द्रष्टव्यः। अतः एकक्षणं नक्षत्राद्वा तत्र
पृथुसेनः इत्येव पाठः अस्ति दृश्यमानः। अतः तदेव काशिकायां तु इत्थमुक्तं किं पृथ्वीसेना यस्य सः पृथुसेनः राजा इति। अस्तु, तर्हि तत्र अस्माभिः यदि भवतामपि पाठः भ्रष्टः दृश्यते, न पृश्रु इति क्वचित् मम पाठे वर्तते, तत् सम्यक् कर्तव्यं, तस्य स्थाने पृथु इति आनयं, पृथुसेनः। तर्हि कथम् अस्य विग्रहः? विग्रहः नाम काशिकायां तु विग्रहः इत्थमुक्तः वर्तते, तदेव किं पृथ्वीसेना यस्य सः पृथुसेनः इति उच्यमानं तत्र वर्तते। तत्र कथं तर्हि विग्रहे तु पृथ्वी इति दृश्यते, समासे समस्तपदे कथं पृथु इति दृश्यते इति चेत् एषा स्पष्टता एतैः न कृता वर्तते। काशिकायां न्यासकारः कथयति, किं कथयति? स्त्रियाः पुंवद्भाषते इति पुंवद्भावः पृथ्वीशब्दस्य पुंवद्भावः भवति, यतः तत्र भाषितपुंसकः शब्दः वर्तते सः। अतः पृथुः इति पुंलिङ्गे भवति, पृथ्वी इति स्त्रीलिङ्गे भवति, अतः पृथु इति आयाति तस्य स्थाने। अतः पृथ्वीसेनः इति तर्हि तत्र किं पृथ्वीसेना यस्य सः पृथुसेनः भवति। तत्र यद्यपि इणः परः वर्तते सकारः, स च तस्मात् सकाराच्च परतः अपेक्षितः एकारोऽपि वर्तते, परन्तु पृथुसेनः इति पृथुषेणः अथवा पृथुसेनः इति न कस्यापि संज्ञा वर्तते, संज्ञा नास्ति इति कृत्वा अत्र षत्वम् अपि न भवति। अतः अत्र सकारः तथैव तिष्ठति, संज्ञा गम्यमाना नास्ति, तावदेव। अग्रिमं प्रत्युदाहरणं पश्यन्तु। अगकारात् किं विश्वक्सेनः इत्युच्यते। तत्र कथं विग्रहः इति चेत् विश्वञ्चति इति विश्वक् नैव विशूचीसेना यस्य, कथं विग्रहः कर्तव्यः? विशूचीसेना यस्य। तत्र अतीव स्पष्टतया न्यासकारः काशिकायाः व्याख्याने लिखितवान्। अस्तु, अस्मादृशानां कृते यदि अत्र व्याख्यात्रा न व्याख्यातं तर्हि किम्, अन्यत्र किं मार्गाः न सन्ति वा? अतः तदेव अहं पुनः पुनः अध्येतॄन् वदन् भवामि, अस्माभिः समग्रमपि द्रष्टव्यम्। अस्माकं पुरतः नानाविधाः व्याख्याः भवेयुः, तत्सर्वम् आलोड्य दृष्ट्वा अस्माभिः स्वकीयाय अवगमनाय प्रयत्नः कर्तव्यः भवति। अस्तु, तर्हि कथं विग्रहः अत्र? विशूचीसेना यस्य इति तत्र विग्रहः क्रियते। क्व? विश्वक्सेनः इत्यत्र। अस्तु, विशूची इत्यस्य रूपसिद्धेः क्रममपि पश्यति, दर्शयति न्यासकारः, सम्यक्तया दर्शयन्नस्ति। पश्यन्तु, विश्वञ्चति इति विशूची इति कथयति सः। तर्हि तत्र ऋत्विग्दद्रिगसृगदिगुष्णिगञ्चुरुञ्चाञ्च इत्यनेन क्विन् इति प्रत्ययः भवति। वि उपसर्गपूर्वक तत्र श्वञ्च इति धातुः स्यात्, तस्मात् धातुः क्विन् प्रत्ययः क्रियते। अनिदिताम् इत्यनेन सूत्रेण तस्य धातोः लोपः भवति, उगितश्च इत्यनेन ङीप् भवति, अचः इत्यनेन अकारलोपः भवति, चौ इत्यनेन दीर्घः भवति। समग्रापि रूपसिद्धिः तेन स्पष्टतया उक्ता वर्तते। तर्हि तत्र विशूची इति शब्दः सिद्ध्यति, विशूचीसेना यस्य इति बहुव्रीहिः भवति। समीचीनं। विशूचीसेना इति लभ्यते, उपसर्जनह्रस्वत्वम्, अर्थात् गोस्त्रियोरुपसर्जनस्य इत्यनेन सेना इत्यस्य ह्रस्वः भवति, विशूचीसेना इति जायते। विशूचीसेना इत्यवस्था, विशूचीसेन इत्यवस्थायाम् अग्रे कथयति तत्र न्यासकारः, स्त्रियाः पुंवद्भाषपुंसकादनुङ् इत्यनेन पुंवद्भावः। पुंवद्भावे सति तत्र
विषूचि इत्यस्य तत्र विश्वक् इति रूपेण रूपं लभ्यते। एवं खलु। प्रत्युदाहरणम् अस्माभिः किम् उदाहृतं वर्तते? अगकारात् किम् इति। तर्हि तत्रापि अत्र वस्तुतः आरम्भात् विग्रहः यः अस्ति सः कथं विग्रहः प्रदर्शनीयः इति चेत् विषु अञ्चति एतादृशे अर्थे विषु उपपदपूर्वकम् अञ्चधातुः अत्र स्वीकर्तव्यः। पुनः शृण्वन्तु। विषु उपपदपूर्वकः अञ्च इति धातुः स्वीकर्तव्यः। तर्हि ऋत्विगदद्रिगसृगदिकुष्णिकञ्च इत्यनेन सूत्रेण क्विन् प्रत्ययः। का स्थितिः जायते? विषु अञ्च। तस्य ततः क्विन् प्रत्ययः क्रियते। विषु अञ्च क्विन्। क्विनः सर्वलोपः। किम् अवशिष्यते? विषु अञ्च। इदानीं यणसन्धिः अस्तु। विश्वञ्च इति भवति। अनिदितां हरोधायाः ङिति इत्यनेन सूत्रेण अञ्च इत्यत्र यः अस्ति ञ इति तस्य अनुनासिकस्य लोपः भवति। अतः किम् अवशिष्यते? विषु अच् इति लभ्यते। यणसन्धिः भवति विश्वच् इति जायते। उगितश्च इत्यनेन सूत्रेण ङीप् भवति। विश्वच् इ विश्वची इति जायते खलु। अचः इति सूत्रेण नाम विश्वच् इ इत्यवस्थायां तत्र विषु अच् इत्यवस्थायां यः अकारः आसीत् खलु तस्य लोपः एव भवति। अतः सः तस्य लोपः यदि भवति तर्हि तन्निमित्तिकः यण् अपि तत्र न तिष्ठति। पश्यन्तु, अवधानेन शृण्वन्तु। विषु अच् इत्यवस्थायाम् अस्माभिः यण् खलु कृतः पूर्वं, परन्तु पश्चात् तत्र अचः इत्यस्य सूत्रस्य प्रवृत्तिः भवति। अतः नाम अच् धातौ यः वर्तते अकारः तस्य लोपः भवति। तर्हि तस्य लोपः यदि जातः तर्हि यण् अपि अधुना न तिष्ठति। कुतः? निमित्तापाये नैमित्तिकस्याप्यपायः। अतः विषु च इत्येव अवशिष्यते। विषु च इत्यवस्थायाम् उगितश्च इत्यनेन ङीप् कृतः एव अस्ति। विषूची इति सिद्ध्यति। समीचीनं? न, विषुची इत्येव सद्यः आगतम् अस्ति। तथा चौ इत्यनेन सूत्रेण विषु इत्यत्र उकारस्य दीर्घः क्रियते। विषूची इति लभ्यते इति तत्र काशिकायां न्यासव्याख्याने स्पष्टतया काचित् प्रक्रिया उक्ता वर्तते। समीचीनं? विषूची सेना यस्य इति खलु विग्रहं कुर्मः। बहुव्रीहि समासः भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति, विषूची सेना इति भवति। विषूची सेना इत्यवस्थायां स्त्रियाः पुंवद्भाषपुंसकादनुं समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इत्यनेन सूत्रेण पुंवद्भावः भवति। नाम ङीपः निवृत्तिः भवति। ङीपः निवृत्तिः यदि भवति तर्हि तत्र किम् अवशिष्यते? ङीपि सति एव अकारलोपः आसीत् इति स्मर्तव्यम्। अचः इत्यनेन विषु अच् इत्यवस्थायां ङीपि सति एव अकारलोपः आसीत्। अपि च तत्र ङीप् यदि न स्थितः पुंवद्भावपक्षे तदा सः अकारः तथैव तिष्ठति। अतः विषु अच् इति तथैव लभ्यते। विषु अच् इत्यवस्थायां पुनः यण् सावकाशः विश्वच् अर्थात् पुंवद्भावे सति विश्वच् इत्येव मूलप्रातिपदिकं तत्र लभ्यते। तर्हि विश्वच् सेना इति आयातं खलु। इदानीं विश्वच् सेना इत्यवस्थायां झलां जषोन्ते इत्यनेन सूत्रेण तत्र यः चकारः वर्तते तस्य जकारः भवति जष्ट्वेन। विश्वज् सेना ततः कुत्वेन गकारः आयाति। विश्वग् सेना इति लभ्यते खलु। तस्य चर्त्वेन पुनः गकारस्य ककारः भवति। विश्वक् सेना इति। तत्र गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः क्रियते। सेना इत्यस्य यः आकारः वर्तते तस्य ह्रस्वः क्रियते। विश्वक् सेना इति लभ्यते।
समीचीनम्। इदानीम् अत्र प्रत्युदाहरणं किम् आरब्धं वर्तते इति चेत् तत् पश्यन्तु भवन्तः। नाम अगकारात् किम् इति उच्यते खलु, विश्वक्सेनः इति। नाम गकारात् परतः विद्यमानस्य सकारस्य षत्वं न भवति एकारे परतः, एवं खलु। अतः अत्र पश्यन्तु, अस्माभिः किञ्चित् सूक्ष्मा दृष्टिः अत्र इतोपि कर्तव्या वर्तते। अस्माभिः विश्वच् सेना इत्यवस्थायां जकारः लब्धः खलु, विश्वज् सेना। तदनन्तरं कुत्वं कृतं। कुत्वं केन कृतं? चोः कुः इत्यनेन खलु। विश्वग् सेना इति खलु लभ्यते। कुत्वस्य नाम कुत्वानन्तरं गकारः लब्धः तत्र। जकारस्य यदा कुत्वं कृतं, चोः कुः च छ ज क ख ग, तृतीयस्य जकारस्य स्थाने गकारः आगच्छति। का स्थितिः लब्धः? विश्वग् सेना। विश्वगसेना इत्यवस्थायां वयं चर्त्वं कुर्मः, एवं खलु। तत्र चर्त्वं केन क्रियते? खरिच, खरिपरे झलाञ्चरः स्युः, एवं खलु। अतः अत्र विश्वक् सेना इति आयाति। इदानीं चर्त्वानन्तरम् अत्र ककारान्तता लभ्यते खलु। ककारान्तता लब्धा चेत् तर्हि तु सकारस्य षत्वं स्यात्। परन्तु अत्र यच्चर्त्वं कृतं तच्चर्त्वं एति संज्ञायामगात् इत्यस्य दृष्टौ अस्ति वा न वा इत्यपि द्रष्टव्यम् अस्ति। तदर्थं खरिच क्वा अस्ति, एति संज्ञायामगात् इति च क्वा अस्ति इति द्रष्टव्यम्। इति चेत् खरिच इति वयं सूत्रं पश्यामः यदि, अष्टमाध्यायस्य चतुर्थपादस्य पञ्चपञ्चाशं सूत्रं भवति, अर्थात् परसूत्रं वर्तते। एति संज्ञायामगात् इति सूत्रं यदि वयं पश्यामः तर्हि एतत्तु तृतीयपादे वर्तते। नाम अष्टमाध्यायस्य तृतीयपादस्य 99तमं सूत्रं भवति। तर्हि त्रिपाद्याम् अपि सूत्रद्वयं वर्तते। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इति वयं कथयामः खलु। अतः विश्वग्सेना इत्यवस्थायामेव तत्र यच्चर्त्वं वर्तते, खरिच इत्यनेन यच्चर्त्वं क्रियते, तच्चर्त्वं न जानाति किम्, एति संज्ञायामगात् इति। यदि गणसूत्रत्वेन अपि इदं स्वीक्रियते, सुषामादिगणे यदि इदं पठ्यते तर्हि अपि न जानाति। कुतः? त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं वर्तते। अतः खरिच इत्यनेन कृतं यच्चर्त्वं तद् असिद्धं वर्तते। असिद्धत्वात् एति संज्ञायामगात् इति सूत्रम् अत्र विश्वक् सेनः इति कृतचर्त्वयुक्तं रूपं ककारसहितं रूपं न पश्यति। परन्तु तत्र कुत्वयुक्तं, नाम जकारस्य यत् कुत्वं कृतं, तत्र गकारः यः लब्धः तद्युक्तमेव रूपं पश्यति, वा न वा? यदि इदानीं कुत्वमपि परिशीलनीयं यदि तदपि परिशीलयितुं शक्यते। चोः कुः। अष्टमाध्यायस्य द्वितीयपादस्य 30 सूत्रं वर्तते, पश्यन्तु। तत्तु पूर्वं वर्तते। पूर्वशास्त्रं तु त्रिपादी जानाति। कस्मात् पूर्वं वर्तते? एति संज्ञायामगात् इति एतस्मात् पूर्वं वर्तते। अतः कुत्वं तु सिद्धं वर्तते, परन्तु चर्त्वं सिद्धं नास्ति। पश्यन्तु तर्हि एतादृशस्थाने पाणिनेः बुद्धिकौशलं पश्यन्तु भोः। शरीरे रोमाञ्चः एव जायते यदा तस्य एतादृशी व्यवस्था अस्माभिः अवगम्यते स्वयमपि। अपि च अत्र एकत्रैव न, अन्येषु कियत्सु नाम तत्र कियत्सु स्थलेषु सः अन्यत्रापि पूर्वत्र सिद्धम् इति आदाय शब्दानां व्यवस्थां कृतवान्। सर्वान्
शब्दान् बुद्धौ संस्थाप्य मया एतेषाम् एवं व्याख्यानं कर्तव्यम्, एवम् अन्वाख्यानं कर्तव्यं वर्तते। समग्रां बृहतीं शब्दव्यवस्थाम् आदाय सः प्रवृत्तवान् इति तस्य महत्त्वं भवन्तः पश्यन्तु। महान् सः, अतः एव सः ऋषिः, महर्षिः, मुनिः इत्युच्यते। भवतु। आं, तर्हि पश्यन्तु, विश्वक्सेना, अस्माकं कः विचारः अत्र प्रवर्तते नाम विश्वक्सेनः इति दृश्यते अस्माभिः तत्र ककारः, परन्तु अस्ति तत्र गकारः एव। कस्य दृष्टौ? एति संज्ञायाम् अगात्। तस्य दृष्टौ तत्र गकारः एव अस्ति इति कृत्वा तस्मात् गकारात् परतः सेनः इत्यस्य सकारस्य षत्वं न भवति। कुतः? अगात् इति निषेधात्। अतः विश्वक्सेनः इत्यत्र गकारात् तु परः सेनः इत्यस्य सकारः नास्ति, ककारात् परः एषः सकारः अस्ति इति तु न शङ्कनीयम्। कुतः? यतः ककारः अत्र खरिच इत्यनेन लब्धः वर्तते, तच्चर्त्वं च प्रकृते एति संज्ञायाम् अगात् इति सूत्रस्य दृष्टौ असिद्धम्। समीचीनम्। अतः अत्र आं जस्त्वं नाम कुत्वं तु सिद्धम्। अतः कुत्वं सिद्धम् इति कृत्वा तत्र गकारं पश्यति, किम्? एति संज्ञायाम् अगात् इति। अतः तत्र सिद्धिर्जायते। नाम सिद्धिः का वर्तते? गकारात् परतः सकारस्य षत्वाभावः अत्र सिद्धिः। अतः विश्वक्सेनः इति सिद्ध्यति। विश्वक्सेनः काचित् संज्ञा वर्तते, अतः परन्तु संज्ञायां सत्यामपि अत्र अगात् इति निषेधवशात् तत्र षत्वं न भवति। अन्यत् सर्वं यद्यदपेक्षितं तत्सर्वम् अत्र अस्ति, परन्तु गकारात् परः अत्र से इति अस्ति, अतः षत्वं न भवति इति स्मर्तव्यम्। समीचीनम्। इति कश्चन विशिष्टः विचारः अस्ति। यद्यपि एतत् सम्बद्धाः सर्वेपि विचाराः पूर्वम् अस्माभिः पठिताः, अतः कृत्वा एव व्याख्यात्रा अत्र किमपि नोक्तम् वा न वा? तथापि अस्माभिः पूर्वं विचारः पठिताः, अतः एतादृशेषु स्थलेषु पूर्वपठितस्य अस्माकं विषयस्य स्पष्टता अस्ति वा न वा, अथवा पूर्वं पठितम् अस्माकं बुद्धौ तिष्ठति वा न वा इति तादृशानां विचाराणाम् आलोडनाय कश्चन उत्तमः एतादृशः अवसरः मध्ये मध्ये आयाति। अतः अस्माभिः सर्वदा आन्तं चिन्तनं कृत्वा तत्र स्पष्टता विधेया। नाम आन्तं यावत्पर्यन्तं विषयस्य स्पष्टता न जायेत तावत्पर्यन्तम् अस्माभिः प्रवर्तनीयम्। एवं किल? भवतु। ततः परम् अग्रे किं कथयति तत् पश्यन्तु। इणकोः इत्येव, इणकोः इति अधिकारः अत्र अस्ति। मध्ये त्रिसूत्र्यां नासीत् सः अधिकारः व्याख्यानात्। कुतः? यतः तदेव ज्योतिष्टोमः इत्यादिषु तत्र षत्वम् अपेक्षितमासीत् इति कृत्वा। अतः किमुदाह्रियते? सर्वसेनः। सर्वसेनः इत्यत्र विग्रहः कथं? सर्वाः सेनाः यस्य इति विग्रहः। बहुव्रीहिसमासः प्रातिपदिकसंज्ञा सुबुलुक्। सर्वा सेना पुंवद्भावः, स्त्रियः पुंवद्भावः इत्यनेन, अतः सर्वसेना इति लभ्यते। अत्र इणकोः इति अधिकारः तत्र आयात्येव, लभ्यते एव। अतः वयं पश्यामः अत्र सकारात् परः एकारः तु अस्ति, तादृशः से इति लब्धः वर्तते, परन्तु इणः परः एषः सवर्णः नास्ति। अकारात् परः स एषः स इति वर्णः वर्तते, अकारात् परः एषः स इति वर्णः वर्तते इति कृत्वा अत्र षत्वं न भवति। सर्वसेनः इत्येव तत्र व्यवह्रियते। समीचीनम्। इति प्रथमं तत्र अष्टाध्याय्याः सूत्रं वा गणसूत्रं वा अस्माभिः पठितं। समीचीनं। द्वितीयं तु अष्टाध्याय्याः सूत्रं गणसूत्रं वा श्वः पठिष्यते, तद् अग्रिमपाठे वयं द्रक्ष्यामः। इति एतावता एते केचन विचाराः अत्र सम्पन्नाः। यद्यपि अत्र प्रक्रियागतः विचारः किञ्चित्, प्रक्रियागते विचारे अत्र किञ्चित् अस्माभिः सूक्ष्मतया प्रवर्तनीयं भवति इति कृत्वा तत्र किञ्चित् मन्दं पाठः अग्रे प्रचलति। तथापि अस्माकं मन्दं पाठः प्रचलतु नाम तत्र नास्ति क्लेशः, परन्तु स्पष्टतापूर्वकं प्रचलतु इत्येव अस्ति उद्देश्यम्।
अतः अत्रैव वयं मङ्गलं कुर्मः। एवञ्च अस्य प्रकरणस्य 19 एषः पाठः अत्र सम्पन्नतां याति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।